ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ति श्रद्धयान्विताः का कृष्ण सत्वमाहोरजस्तमः त्रिविधा भवति श्रद्धा देहीनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोयं पुरुषो यो यश्रद्ध एव सः यजन्ते सात्विका देवान् यक्षरक्षंसिराजसाः प्रेतान् भूतगणौश्चान्य यजन्ते तामसा जनाः अशास्त्रविहितं घोरन् तप्यन्ते एतपो जनाः कामरागबलान्विताः कर्षयन्तश्शरीरस्थं भूतग्राममचेतसः माञ्चवान्तश्शरीरस्थन् तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानन् तेषां भेदमिमं शृणु आयुसत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रश्चास्निग्धा स्थिरा हृद्या आहारात्विकप्रियाः कट्वं लवनात्युष्ण तीक्ष्णवृक्ष विदाहिनः आहाराज श्रेष्ठा दुखशोकामय प्रद यातयाम गुति पर उचिष्टमी चा मेद्यम भोजनंतामस प्रियलाकांक्षी विधिदृष्टो य ईज्यते यष्टव्यमेवेति समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्तमपि चैव यत् ईज्जते भरतश्रेष्ठ तं यज्ञं विद्धिराजसम् विधेहीन मसृष्टान्नं मन्त्रहीन श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देव द्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरन्तपुच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं यत् स्वाध्यायाभ्यासनञ्च वाङ्मयन्तपुच्यते मनःप्रसादः सौम्यत्वं भावसंशुद्धिरित्येतत् तपो मानसमुच्यते मनःप्रसाद सौम्यत्वं मौनमात्मा विनिग्रह भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तन् तपस्तत् त्रिविधन्नरैः अफलाकाङ्क्षिभिर्युक्तैस् सात्विकं सत्कारमान सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परशोत्सादनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यज्ञानीयते नुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्युप्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टन् तद्दानं राजसं स्मृतम् अदेशकाले यद्यानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिभितस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादुमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्तास् सततं ब्रह्मवादिना तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभि सद्भावे साधुभावे च सदिते तत्प्रयुज्यते प्रशस्ते कर्मणि तथा सशब्दपार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धयाहुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थो न तत्प्रीत्यनो इह हरि ओं तत्सदिति उपनिषस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु ॐ श्रीकृष्णार्पणमस्तु